ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇಂದು ನಾವು ಶ್ರೀ ಶನಿದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಎಷ್ಟೇ ದೊಡ್ಡ ಶನಿದೋಷವಿದ್ದರೂ ಅದು ನಿವಾರಣೆಯಾಗುತ್ತದೆ. ಮಾನಸಿಕ ಚಿಂತೆಗಳು ದೂರವಾಗುತ್ತವೆ, ಹಣಕಾಸಿನ ಸಮಸ್ಯೆ ನಿವಾರಣೆಯಾಗುತ್ತದೆ, ಸುಖ ಸಮೃದ್ಧಿ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಎಲ್ಲ ರೀತಿಯ ಪ್ರಾಣಿ ಭಯ ದೂರವಾಗುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಗ್ಯಾಸ್ಟ್ರಿಕ್ ಸಮಸ್ಯೆಯಿಂದ ತಲೆ ಸುತ್ತುತ್ತಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಸ್ವಲ್ಪ ಜೀರಿಗೆ ಮತ್ತು ಸ್ವಲ್ಪ ಕೊತ್ತಂಬರಿ ಬೀಜವನ್ನು ತೆಗೆದುಕೊಂಡು ಚೆನ್ನಾಗಿ ಕುಟ್ಟಿಕೊಳ್ಳಿ. ನಂತರ ಇದನ್ನು ಒಂದು ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಬಿಸಿ ಮಾಡಿ ಕಷಾಯವನ್ನು ತಯಾರಿಸಿಕೊಂಡು ಕುಡಿಯಿರಿ. ಈ ರೀತಿ ಪ್ರತಿದಿನ ಈ ಕಷಾಯವನ್ನು ಸೇವಿಸಿದರೆ ತಲೆ ಸುತ್ತುವಿಕೆ ಕಡಿಮೆಯಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಶನಿದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ ಪೀಡ್ಯಂತೆ ಸರ್ವೇ ವಿಷಮಸ್ಥಿತೇನ ತಸ್ಮೈ ನಮಃ ಶ್ರೀ ವಿನಂದನಾಯ ನಮಃ. ನರಾ ನರೇಂದ್ರಾಃ ಪಶವೋ ಮೃಗೇಂದ್ರಾ ವನ್ಯಾಶ್ಚ ಯೇ ಕೀಟಪತಂಗಭೃಂಗಾ. पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा। पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा। पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा। पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा। पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः। श्रीविनन्दनाय नमः।